अथ 32 सर्गः। ततः शाखान्तरे लीनम् दृष्ट्वा चलितमानसा वेष्टितार्जुनवस्त्रम् तम् विद्युत्सङ्घातपिङ्गलम् सा ददर्श कपिम् तत्र प्रश्रितम् प्रियवादिनम् फुल्लाशोकोत्कराभासम् तप्तचामीकरेक्षणम् साथ दृष्ट्वा हरिश्रेष्ठम् विनीतवदवस्थितम् मैथिली चिन्तयामास विस्मयम् परमम् गता अहो भीममिदम् सत्त्वम् वानरस्य दुरासदम् दुर्निरीक्ष्यमिदम् मत्वा पुनरेव मुमोहसा विललापभृशम् सीता करुणम् भयमोहिता राम रामेति दुःखार्ता लक्ष्मणेति च भामिनी रुरोद सहसा सीता मन्दमन्दस्वरा सती साथ दृष्ट्वा हरिवरम् विनीतवदुपागतम् मैथिली चिन्तयामास स्वप्नोऽयमिति भामिनी सा वीक्षमाणा पृथुभुग्नवक्त्रम् शाखामृगेन्द्रस्य यथोक्तकारम् ददर्श पिङ्गप्रवरम् महार्हम् वातात्मजम् बुद्धिमताम् वरिष्ठम् सा तम् समीक्ष्यैव भृशम् विपन्ना गतासु कल्पेव बभूव सीता चिरेण संज्ञाम् प्रतिलभ्य चैवम् विचिन्तयामास विशालनेत्रा स्वप्नो मयायम् विकृतोऽद्य दृष्टः शाखामृगः शास्त्रगणैर्निषिद्धः स्वस्त्यस्तु रामाय स लक्ष्मणाय तथा पितुर्मे जनकस्य राज्ञः स्वप्नो हि नायम् न हि मेऽस्ति निद्रा शोकेन दुःखेन च पीडितायाः सुखम् हि मे नास्ति यतो विहीना तेनेन्दुपूर्णप्रतिमाननेन रामेति रामेति सदैव बुद्ध्या विचिन्त्य वाचा ब्रुवती तमेव तस्यानुरूपम् च कथाम् तदर्थामेवम् प्रपश्यामि तथा शृणोमि अहम् हि तस्याद्य मनोभवेन सम्पीडिता तद्गत सर्वभावा विचिन्तयन्ती सततम् तमेव तथैव पश्यामि तथा शृणोमि मनोरथः स्यादिति चिन्तयामि तथापि बुद्ध्यापि वितर्कयामि किम् कारणम् तस्य हि नास्ति रूपम् सुव्यक्तरूपश्च वदत्ययम् माम् नमोऽस्तु वाचस्पतये सवज्रिणे स्वयम्भुवे चैव हुताशनाय अनेन चोक्तम् यदिदम् ममाग्रतो वनौकसा तच्च तथास्तु नान्यथा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 32 सर्गः।